श्री गजानन अष्टोत्तरशत नामावली। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वैमातुराय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीपाय नमः। ॐ सुखानिधये नमः। ॐ सुराध्यक्षाय नमः। ॐ सुरारिघ्नाय नमः। ॐ महागणपतये नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ हिरम्बाय नमः। ॐ लम्बाजठराय नमः। ॐ ह्रस्वग्रीवाय नमः। ॐ महोदराय नमः। ॐ मदोत्कटाय नमः। ॐ महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलास्वराय नमः। ॐ प्रमदाय नमः। ॐ प्रथमाय नमः। ॐ प्राज्ञाय नमः। ॐ विघ्नकर्त्रे नमः। ॐ विघ्नहर्त्रे नमः। ॐ विश्वानेत्रे नमः। ॐ विराटपतये नमः। ॐ श्रीपतये नमः। ॐ वाक्पतये नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवाप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ बाले नमः। ॐ बलोत्थिताय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पुष्णे नमः। ॐ पुष्करोत्सिप्तवारिणे नमः। ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ मन्त्राकृते नमः। ॐ चामिकरप्रभाय नमः। ॐ सर्वाय नमः। ॐ सर्वोपस्याय नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जराशूरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ ধৃতিমতে নমঃ। ॐ কামিনে নমঃ। ॐ কপিত্তপনসপ্রিয়ায় নমঃ। ॐ ব্রহ্মচারিণে নমঃ। ॐ ব্রহ্মরূপিণে নমঃ। ॐ ব্রহ্মবিদ্যাদিদানভুবে নমঃ। ॐ জিষ্ণবে নমঃ। ॐ বিষ্ণুপ্রিয়ায় নমঃ। ॐ ভক্তজীবিতায় নমঃ। ॐ জিতমন্মদায় নমঃ। ॐ ঐশ্বর্যকারণায় নমঃ। ॐ জ্যায়সে নমঃ। ॐ যক্ষ কিন্নর সেবিতায় নমঃ। ॐ গঙ্গাসুতায় নমঃ। ॐ গণাধীশায় নমঃ। ॐ গম্ভীরানীনদায় নমঃ। ॐ বাটবে নমঃ। ॐ অভীষ্টবরদায় নমঃ। ॐ জ্যোতিষে নমঃ। ॐ ভক্তনিধয়ে নমঃ। ॐ ভাবগম্যায় নমঃ। ॐ মঙ্গলপ্রদায় নমঃ। ॐ অব্যক্তায় নমঃ। ॐ অপ্রাকৃত পরাক্রমায় নমঃ। ॐ সত্যমার্মিণে নমঃ। ॐ শাখয়ে নমঃ। ॐ সরসাম্বুনিধয়ে নমঃ। ॐ মহিষায় নমঃ। ॐ দিব্যাঙ্গায় নমঃ। ॐ মণিকিঙ্কিণী মেখলায় নমঃ। ॐ সমস্ত দেবতামূর্তয়ে নমঃ। ॐ সহিষ্ণবে নমঃ। ॐ সততোত্থিতায় নমঃ। ॐ বিঘাতকারিণে নমঃ। ॐ বিশ্বাগদৃশে নমঃ। ॐ বিশ্বারক্ষাকৃতে নমঃ। ॐ কল্যাণগুরবে নমঃ। ॐ উন্মত্তবেশায় নমঃ। ॐ অপরাজিতে নমঃ। ॐ সমস্ত জগদাধারায় নমঃ। ॐ সর্বৈশ্বর্যপ্রদায় নমঃ। ॐ আক্রান্ত চিদচিৎপ্রভবে নমঃ। ॐ শ্রী বীনেশ্বরায় নমঃ। ইতি শ্রী গণেশ অষ্টোত্তর শতনামাবলী। শ্রী 33 কোটি দেবতা মঙ্গলাস্তোত্রাম। গণাধীপো ভানু শশীধরাসুতো বুধো গুরুর্ভার্গবা সূর্যানন্দনা রাহুশ্চ কেতুশ্চ পরাম নবগ্রহা কুর্বন্তু বা পূর্ণমনোরথাম সদা। উপেন্দ্রা ইন্দ্রো বরুণো হুতাসনাস ত্রিবিক্রমো ভানু সখাশ্চতুর্ভুজা গন্ধর্বযক্ষুরগসিদ্ধচারণা কুর্বন্তু বা পূর্ণমনোরথাম সদা। নালো দধীচি সগরা পুরুরবা শাকুন্তলেয় ভরতো ধনঞ্জয়া রামত্রয়াম বৈন্যা বলি যুধিষ্ঠিরা কুর্বন্তু বা পূর্ণমনোরথাম সদা। মনুমরীচি ভৃগুদক্ষ নারদা। पाराशरो व्यास वसिष्ठ भार्गवा वाल्मीकि कुम्भोद्भव गर्ग गौतमा कुर्वन्तु वा पूर्णा मनोरथां सदा ब्रह्मा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मी गजेन्द्रा सचराचराधरा कुर्वन्तु वा पूर्णा मनोरथां सदा गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी नेत्रावती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वा पूर्णा मनोरथां सदा तुङ्गप्रभासो गुरुचक्रपुष्करां गया विमुक्ता बदरी वटेश्वरा केदारपम्पा सरसश्च नैमिषा कुर्वन्तु वा पूर्णा मनोरथां सदा शङ्खश्च दुर्वासितपत्रचामरां मणिप्रदीपो वररत्नकाञ्चनां सम्पूर्णकुम्भासुरीतो हुतासना कुर्वन्तु वा पूर्णा मनोरथां सदा प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने धर्मार्थकामाय जयाय भासिता व्यासेन कुर्यात्त मनोरथां हितात् इति श्रीव्यासकृतां 33 कोटि देवतामङ्गलास्तोत्रम्। ॐ।